जीवः इति चिन्तयित्वा एव याथार्थेन आत्मा सर्वदा भवति। अतः सत् एव यत् अस्ति आत्मा नामरूपाभ्यां च परिणमते अस्माकं दृष्ट्या इत्यर्थः। अतः यद्वयम् इदानीं पश्यामि शृणोमि यत्किञ्चित् करोमि तत् सर्वमपि भ्रमादीनम् एव यथार्थेन तदपि नास्ति एव अस्तु अग्रे इत्येवं दक्षिणामूर्तिसम्बद्धश्लोकानां विषये नेक्स्ट् किमपि नास्ति। दक्षिणामूर्तिश्लोकसम्बद्धविचाराः समाप्ताः। इदानीं भवन्तः द्वितीयं स्लैड् आरम्भं कर्तुं शक्नुवन्ति। इदानीं समाप्तमत्र शङ्कराचार्यैः लिखिताः ग्रन्थाः बहवः सन्ति। तत्र श्लोकद्वयम् अथवा ग्रन्थद्वयं पठितम् अस्माभिः। द्वितीयं पीपीटी। इदानीं वयं किं पश्यामः इत्युक्तौ एतावत्पर्यन्तम् अधिकारी इति प्रश्नः आगतः। तर्हि who is eligible to understand or learn this Advaita is the question. Then how he has to practice is the question. Then we are talking about karma, all these things. What are they? Karma. If I do karma, what will happen? If I don't do karma, what will happen? These kind of questions. So we have spoken about Maya so much. Then what kind of Maya is that? What kind of powers it has? Okay. So whether Atma only is going to create, or in that Atman, a kind of Maya what is there, that is going to create the world. All these questions will be answered here onwards. Okay. Vedanta iti ekam PPT अस्ति खलु तत् स्थापयामि। प्रथमं स्थापितमस्ति। फर्स्ट we have started. तदेव अत्र अहं लिखितवान् अस्मि केचन मूलभूत अंशाः ये च ज्ञातव्याः सन्ति तेषां विचारे चर्चा इत्युक्तौ अवगमनं तावदेव। तर्हि तत्र वेदान्तः इति प्रश्नः अस्ति। वेदान्तः इत्युक्तौ कः अर्थः इति प्रथमं। कः अर्थः वेदान्तः इत्युक्तौ वेदस्य अन्तम् इत्यर्थः। वेदस्य अन्ते किम् अस्ति तर्हि? उपनिषत् सन्ति। अतः वेदे कति भागाः सन्ति? कतिदा वेदं विभागं कुर्मः? केते? नहीं एकस्मिन्नेव वेदे कति भागाः? संहिता, ब्राह्मण, आरण्यकं पुनश्च उपनिषत्। यत्र संहिता इत्यत्र केवलं मन्त्रभागाः पठिताः ते संहिता। यत्र ब्राह्मणभागः इत्युक्तौ तेषां मन्त्राणां कुत्र कुत्र उपयोगः इति प्रयोजनम् उद्दिश्य प्रवर्तते तत्सर्वं ब्राह्मणम्। आरण्यकम् इत्युक्तौ ये च वानप्रस्थाश्रमिणः भवन्ति, वानप्रस्थाश्रमे ये च भवन्ति तेषां कथं व्यवहारः भवेत् इति विषये, पुनश्च षोडश संस्काराः इति उच्यते खलु तद्विषये, नेक्स्ट् स्लैड्, तद्विषये, पुनश्च तदेव ब्रह्मचारी इत्यादि आश्रमविषये इत्येवम् आरण्यके भवति। उपनिषदि केवलं ज्ञानविषये, आत्मज्ञानविषये भवति। अतः एव वेदान्तः वेदस्य अन्त्यभागः अथवा अन्तिमः भागः एव उपनिषद्रूपेण कथ्यते। तर्हि उपनिषद नाम्ना एक गष्टिभागम् अस्ति वा? उपनिषद ब्राह्मणे मध्ये अथवा आरण्यके मध्ये एव अस्ति न? सत्यम्। उपनिषद आरण्यक ब्राह्मण संहिता एतत् चतुष्टयमपि सर्वत्र अस्ति। सर्वत्र इत्युक्तौ भवन्तः संहिताम् उद्घाटयन्ति चेत् तत्रापि ब्राह्मणम् अस्ति, तत्रापि आरण्यकम् अस्ति, उपनिषद्वाक्यमपि अस्ति। ब्राह्मणे अपि संहितावाक्यानि सन्ति, अन्यदपि अस्ति। एवञ्च उपनिषदि अपि सर्वं भवति। परन्तु केवलम् आत्मनः आत्मसम्बद्धविषयाः यत्र उक्ताः तान् उपनिषदिति सामान्यतः व्यवहारः नास्ति चेत् इदानीं बृहदारण्यकम् इति अस्ति, तद् आरण्यकोपनिषत्। उपनिषदिति भिन्नरूपेण नास्ति खलु, ईशावास्यम् इति उपनिषत् तिष्ठति तत्र, बृहदारण्यकम् इति आरण्यकमेव उपनिषत् तत्र। अतः त्रीणि भागानि सत्यम्। उपनिषत् एकं भिन्नभागम् एव नास्ति। बहुशः ब्राह्मणे अथवा आरण्यके मध्ये एव
अन्तर्भावः तैत्तिरीय उपनिषद नारायण उपनिषद तैत्तिरीय आरण्यके मध्ये अस्ति ऐत्तिरीयं सर्वं मैत्रेयी ब्राह्मणे उपनिषद नाम्ना एकं नास्ति भिन्न व्यष्टिभावं व्यष्टिभावः नास्ति भिन्नभावः नास्ति सर्वमपि तत्र अन्तर्भवितमेव अस्ति तर्हि वेदान्तः इत्युक्तौ तर्हि आत्मनः अस्तित्वे प्रमाणीभूताः उपनिषदः पुनश्च उपनिषत् साहाय्यक शारीरिकसूत्राणि इति अर्थः भवति कः अर्थः आत्मा अस्ति वा न वा इति विषये ये च ग्रन्थाः वदन्ति यः वेदभागः वदति सः भागः पुनश्च तत् प्रमाणीकर्तुं सत्यम् एवं सत्यम् अस्ति वेदेन यदुक्तं तत् सम्यक् एव इति युक्तिद्वारा अवगम्यते खलु तादृश शारीरिकसूत्रम् इत्युक्तौ ब्रह्मसूत्राणि इत्यर्थः अतः उपनिषत् पुनश्च शारीरिकसूत्राणि आत्मनः अस्तित्वे प्रमाणभूतं यत्किञ्चित् प्रमाणं भवेत् प्रूफ् भवेत् then what is the proof to understand Atman's existence? Then the proof is Upanishad and Brahma Sutra. That is the answer. सामान्यतः वेदस्य अन्तः वेदान्तः इत्येवं पुनश्च वेदान्त तत्सम्बद्ध इतरे ग्रन्थाः इत्युक्ते स्मृत्यादयः भगवद्गीता स्मृतौ अन्तर्भवति अथवा भिन्नाः स्मृतयः अपि सन्ति ये च आत्मनः अस्तित्वविचारे वदन्ति सो एतत् सर्वमपि वेदान्तपदेन ग्राह्यम् अथवा वेदान्ते एव अन्तर्भवन्ति इत्यर्थः नेक्स्ट् अत्र प्रथमम् एतदेकः भिन्नः अत्र अयं विचारः भिन्नः अस्ति अनुबन्धचतुष्टयम् इति अस्ति तत्र अधिकारी सम्बन्ध विषय प्रयोजन इति चत्वारः विषयाः भवन्ति एतेषां चतुर्णाम् एकत्रीकरणम् एव बन्धनम् एकत्रीकरणं चतुर्णां सम्बन्धः अधिकारी इत्युक्तौ यः तत्र द पर्सन हू इस् एलिजिबल देन् what is the subject, what is the benefit, then relation between prayojana and vishaya, that is what sambandha. So these four things together are called anubandha chatushtayam ityartha. Tani adhikari main question is mukhya prashna ayamev bhavati vishayastu janimah atmajnanamev vishayastha prayojanam atmajnanena kim bhavati sarvavijnanam tatsarvam avagम्यते तर्हि कः अधिकारी इति प्रश्नः तर्हि उत्तररूपेण विधिवदधीत वेद वेदांगः इति प्रथमः अंशः यः आत्मज्ञानम् अवगन्तुम् आत्मज्ञानं प्राप्तुं गच्छति तस्य प्रथमः मुख्यः अंशः भवेत् सः वेदांगम् अधीतवान् स्यात् इत्युक्तौ सम्पूर्णवेदानाम् अध्ययनं तथैव वेदाङ्गानां च अध्ययनं भवेत् वेदाङ्गाः कति सन्ति मिलित्वा कति वेदाः चत्वारः कति वेदाङ्गानि षट् वेदाः मिलित्वा दश एते मुण्डकोपनिषदनुसारेण एते दश अपि परा अपरा एव सत्यं खलु मुण्डकोपनिषदनुसारेण तत्र अपरा ऋग्वेदो यजुर्वेदः इत्येवं दश अपि अपरविद्यायामेव अन्तर्भवन्ति किमर्थं वेदाङ्गस्य अध्ययनं वेदाङ्गः के ते वेदाङ्गानि कानि मीमांसकमस्ति व्याकरणं किं तत् न्यायः तद् दर्शनं तत् किं तत् वेदान्तः षड् वेदान्तः वेदपरिचयः अभवत् खलु तत् सर्वं दर्शनेषु भवति व्याकरणं निरुक्तं शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं कल्पः इत्येवं षट् वेदान्तानि सन्ति येषाम् अध्ययनम् अनिवार्यं वेदाध्ययने वेदाध्ययनार्थं येषाम् अध्ययनम् अत्यन्तम् अनिवार्यं तानि वेदाङ्गानि इति कथ्यन्ते यदि व्याकरणस्य अवगमनं नास्ति तर्हि वेदस्य पदविभागादिकं न ज्ञायते यदि निरुक्तं नास्ति तर्हि वेदे प्रयुक्तपदस्य अर्थः कः इति न ज्ञायते यदि छन्दस् न अवगम्यते कस्मिन् छन्दसि अयं मन्त्रभागः वर्तते कः तत्र ऋषिः कः प्रधानः देवता इत्यादि विषयाणाम् अवगमनं न भवति कल्पः यदि न अवगम्यते तर्हि तेषां कर्ममार्गे तेषां मन्त्राणाम् उपयोगः कुत्र इति न ज्ञायते ज्योतिष्यं यदि नास्ति तर्हि कस्मिन् काले एतेषां मन्त्राणां पठनं
तत्र बहुत्र सन्ति केचन किं मन्त्रभागाः उपांशुरूपेण कथनीयाः तद्वत् केचन मन्त्रभागाः प्रातः एव पठनीयाः केचन सायङ्काले एव केचन एतत् सर्वं केचन तद्वदेव केचन मन्त्रभागाः वर्षे एकस्मिन् दिने अस्मिन् अवसरे एव पठनीयः अस्ति इत्यादि विभागाः सन्ति एतत् सर्वं ज्योतिषी अध्ययनेन अवगम्यते नास्ति चेत् नावगम्यते अतः वेदाङ्गस्य अध्ययनम् अत्यन्तम् अनिवार्यं भवति वेदानाम् अवगमने अतः अधीतवेदः वेदाङ्गः एव प्रथमः अंशः तर्हि विधिवत् इत्यस्य कः अर्थः का सा विधिः समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठं यः समित्पाणि सन् गुरुम् उपसृत्य इत्यर्थः गुरुमुखादेव उच्चारण अनुच्चारण इत्युक्तौ गुरुः पाठयति शिष्यः पुनः तद् वदति एवं रूपेण गुरुशिष्यरूपेण आचार्यशिष्यरूपेण यः विषयः प्रबोध्यते तद्वदेव तथा विधिरूपेण यः वेदाङ्गम् अधीतवान् सः पुनश्च कः गुणः भवेत् आपाततः अधिगत अखिल वेदार्थः अस्मिन् जन्मनि जन्मान्तरे वा इति द्वितीयः अंशः केवलं वेदस्य पुनः पुनः उच्चारणं न वेदस्य अर्थानामपि अवगमनं भवेत् इत्यर्थः सामान्यतः समग्रतया वेदस्य अर्थावगमनमपि यस्मिन् अस्ति यः वेदस्य अर्थमपि अवगच्छति तादृशः अस्मिन् जन्मनि जन्मान्तरे वा इति किमर्थम् अस्मिन् जन्मनि एतत् मम जन्म अस्ति अस्मिन् जन्मनि अहम् अध्ययनं कृतवान् स्याम् नास्ति चेत् पूर्वस्मिन् जन्मनि वा मम वेदाध्ययनं स्यात् नास्ति चेत् अहम् अधिकारी नास्ति किमर्थं ते जन्मान्तरे इत्युक्तम् उदाहरणार्थं विदुरः अस्ति सः ज्ञानी इति परिगण्यते विदुरस्य वेदाध्ययने अधिकारः नास्ति किमर्थं सूत्रत्वात् अस्मिन् विदुरस्य तस्मिन् जन्मनि वेदाध्ययनं नास्ति तस्य पूर्वस्मिन्नेव जन्मनि विद्यमान वेदाध्ययन संस्कारात् सः विदुरः भूत्वा महाभारते यदा आसीत् तस्मिन् काले तस्य ज्ञानं जातम् इत्यर्थः अतः एव अस्मिन् जन्मनि वा पूर्वस्मिन् जन्मनि वा तस्य वेदाध्ययनं स्यात् तर्हि मम yeah might be but for Viduras and only dharma shastras and smritis puranas there is no vedadhyayana adhikara nasti विफलस्य अन्य शास्त्राणाम् अध्ययनं भवितुम् अर्हति वेदाध्ययने अधिकारः नास्ति किमर्थम् उपनयन संस्कारे अधिकारः नास्ति अतः एवं च अधिगत अखिल वेदार्थः भवति इदानीम् एकः प्रश्नः भवति इदानीं पश्यन्तु अस्मिन् जन्मनि अहं वेदम् अधीतवान् अथवा अहं किमपि उपनिषद् अधीतवान् तर्हि मम संस्कारः इति कथ्यते यदि पूर्वजन्मनः संस्कारः नास्ति तर्हि मम इच्छा वेदाध्ययने न स्यादेव केवलं पूर्वजन्म संस्कारस्य वासनया अस्मिन् जन्मनि अहं पुण्यमार्गे वा पापमार्गे वा गन्तुं शक्नोमि यदि अहम् अस्मिन् जन्मनि कस्मिंश्चित् पापकर्मणि रतः इत्युक्तौ मम वासना तथा अस्ति तत् मां न त्यजति इत्यर्थः तद्वदेव अस्मिन् जन्मनि यदि अहं पुण्यकर्मणि रतः तर्हि मम पूर्ववासनावशादेव यद्यपि मम मित्राणि सन्ति बहूनि मित्राणि ते आह्वयन्ति बहिः आगच्छन्तु तत्र गच्छामः एवं कुरु अहं न गच्छामि किमर्थं मम वासना एवम् अस्ति सा मां न त्यजति अतः एव पूर्वस्मिन् जन्मनि कथं जातमिति न ज्ञायते यावत् शक्यं तावत् सत्सङ्गः सर्वदा अपेक्षितः इत्येव सुभाषितं वर्तते खलु अतः जन्मान्तरस्य वासना तथा भवति तद्वदेव पुनश्च अयं द्वितीयः अंशः तृतीयः कः अंशः काम्यं निषिद्धं वर्जयित्वा नित्य नैमित्तिक प्रायश्चित्त उपासना भवेत् एतत् सर्वमपि कर्म काम्यं कर्म निषिद्धं कर्म नित्यं कर्म नैमित्तिकं कर्म प्रायश्चित्तं कर्म उपासना सर्वमपि कर्मणि सर्वेषामपि कर्मणि एव अन्तर्भावः तत्र यः आत्मज्ञानार्थं प्रयतते सः काम्यं कर्म पुनश्च निषिद्धं कर्म द्वयमपि त्यजेत् सर्वात्मना इत्यर्थः काम्यं कर्म इत्युक्तौ कः अर्थः मम कृते एतद् अपेक्षितम् इति धिया यत्किञ्चित् कर्म करोमि तत् न भवेत् निषिद्धं कर्म इत्युक्तौ अन्यान् मारयितुं वामाचारादिप्रयोगः तादृशकर्म न कुर्यात्
सो एतद् अतः एतद्द्वयं वर्जयित्वा प्रतिनित्यं कर्माणि अनुष्ठीयन्ते खलु सन्ध्यावन्दनादिकं नित्यकर्म नैमित्तिकं दर्शयाग पौर्णमासी एतादृशं तद्वदेव प्रायश्चित्तं मया तु यत्किञ्चित् अपराधः कश्चन अपराधः कृतः वर्तते तदर्थं तत् शमनार्थम् अहम् एकं कर्म करोमि उदाहरणार्थं सन्ध्यावन्दनकरणसमये किमुच्यते कालातिक्रमदोषपरिहारार्थम् इदमर्घ्यम् इति चतुर्थम् अर्घ्यं दीयते विशेषेण किमर्थं कदा सन्ध्यावन्दनं करणीयं कस्मिन् समये इत्युक्ते सन्ध्याकाले सन्ध्याकाल अतीतः प्रातः न उत्थितवान् अतः किं करोमि अष्टवादनसमये सन्ध्यावन्दनं करोमि चेत् कालातिक्रमदोष परिहारार्थम् अर्घ्यं तर्हि प्रायश्चित्तं कर्म कथञ्चित् भवति खलु प्रतिदिनम् अहं विलम्बेनैव उत्थाय करोमि एकम् अर्घ्यं पुनः तथा न भवेत् परन्तु उपासना इत्युक्तौ शाण्डिल्यविद्या कृच्छ्र अतिकृच्छ्र इत्येवं बहवः भवन्ति तद्विषये एव अग्रे नेक्स्ट् तर्हि कर्माणि कानि इति विशेषेण काम्यं स्वर्गादयः स्व इष्टसाध्याः ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यमस्ति यदि कश्चन स्वर्गकामः अहं स्वर्गं गच्छामि अथवा स्वर्गः मया गन्तव्यः इति चिन्तयति I need to go to Swarga to enjoy all the heavenly things pleasures that moment एतद् ते मीमांसकाः तद्वद् वदन्ति अस्तु अहम् अहं कृतवान् एतावत् पुनः करोमि ज्योतिष्टोमयागं यः करोति सः स्वर्गं गच्छति अतः अहं स्वर्गं गच्छामि इति धिया अहं ज्योतिष्टोमयागं करोमि इत्युक्तौ किं भवति तत्र इच्छा इत्युक्तौ कः अर्थः कामना कामः यत्र कामः न भवेत् पुत्रकामेष्टि पुत्रः जायते इति पुत्रकामेष्टि पुत्रस्य कामनया पुत्रकामेष्टि अग्निष्टोमः अपि तथैव किं तद्वदेव अग्निचयनादिकम् एतत् सर्वम् अस्माकम् उत्तरोत्तर अभिवृद्ध्यर्थं यत्किञ्चित् स्वार्थपरतया विद्यमान कामनया कुर्मः एतादृशं कर्म तत्र कारीरी इष्टि इति एकमस्ति कारीरी इष्टि इत्युक्तौ कः अर्थः कारीरी इति एकस्य यज्ञस्य नाम भवति तस्य यत्र वृष्टिः where there is no rain they are going to perform this karirishti then there would be heavy rain so okay karirishti is the vrishti kamah यद्यपि तत् तदेव तत् दुःखं खलु अस्ति तो भिन्नः विचारः in our yes I don't know for which this number yes correct for what was this one okay yes right so these kind of all karmas are kamya karma after having some desire I need this that's the reason I'm going to do so this karma should be we should not perform that one nishiddham karma kamyam तर्हि sorry काम्यमपि वर्जयेत् इत्यर्थः काम्यं कर्म त्यजेत् इत्यर्थः निषिद्धं कर्म कथं तर्हि शेनयागः पुनः शेनयागः इत्युक्तौ शत्रुः संहारार्थं शेनयागः इति उच्यते तत्सर्वं वेदेषु उक्तमेव अस्ति कर्म मम शत्रुः कश्चन वर्तते तस्य संहारार्थम् अहं शेनयागादिकं करोमि गरुडचयन अपि तथैव शेनयागः गरुडचयनं रात्रिश्राद्धः एतदपि मम कृते कश्चन अनपेक्षितः तम् अस्माकं तम् अहं निवारयामि इति धिया यदि कर्म क्रियते तत् निषिद्धं कर्म इति उच्यते रात्रिश्राद्धः रात्रौ श्राद्धं न क्रियते अतः रात्रिश्राद्धादिकम् अनन्तरं ब्राह्मणहननादिकं तत् किं तत् कुत्र अस्ति खलु ब्रह्महत्यां वा एते गृह्णन्ति अनन्तरं भ्रूणहत्या ब्रह्महत्या एतत् सर्वं निषिद्धं कर्म नरकादि अनिष्टं तर्हि किं साध्यते तैः ताभिः कर्मभिः किं साध्यते इत्युक्तौ नरकादि अनिष्टसाधनम् अनिष्टमेव सर्वदा सिद्ध्यति अतः तादृशमपि कर्म सर्वात्मना त्यजेत् यत् इच्छा स्वर्गादि इच्छारूपेण विद्यमानं कर्म नरकादि अनिष्टं कर्म द्वयमपि सः त्यक्तवान् स्यात् प्रथमं तर्हि किं कुर्यात् सः नित्यं कर्म इत्युक्तौ कः अर्थः उक्तं करणे प्रयोजनं नास्ति अकरणे दोषः संध्यावन्दनार्थं by doing sandhyavandana every day in the morning afternoon and in the evening time what is the benefit there is no benefit really shastra says that by doing sandhyavandana no benefit nothing
If you don't, then why should I do? Let us not do. Then you will get papa. So that kind of karma is this one. So nityam atah eva nityam karma iti uchyate. So karane vishesha, no, if you do, no benefit. Papa is there. That's the point. Yes, yes, Swami also same thing. Yes. So atah प्रत्यवाय दोषाः इति आगच्छन्ति. Yes, sir. Obviously, that is there. But विशेषेण स्वार्थपरतया किमपि प्रयोजनं न भवति इत्यर्थः. तदेव तदग्रे उच्यते पुनश्च. किं तर्हि किमर्थं नित्यनैमित्तिककर्माणाम् अनुष्ठानम् इति अग्रे उच्यते तद्विषये. नैमित्तिकं किं तर्हि? नैमित्तिकम् इत्युक्तौ occasionally we perform some karma. Okay. Sir? Yes, Shraddha. That is how they have explained. Jateshti, Shraddham, Darshayagah, Purnamasiyaga. Darshayagah, Purnamasiyaga इत्यादिकं पौर्णिम्यां पूर्णमासीयागः, अमावास्यायां दर्शयागः इत्युक्तं प्रति 15 दिने एकः यागः अनुष्ठीयते. श्राद्धं पितृश्राद्धादिकं करणीयम् एव एवकार इत्युक्तौ you need to do, there is no other option, you cannot leave like that. Then जातेष्टि इत्युक्तौ नूतनतया पुत्राणाम् इत्युक्तौ पुत्री-पुत्र कश्चित्, ओके, तस्य जननानन्तरं जातेष्टि इति क्रियते. जातस्य अनन्तरं जननानन्तरं तादृशं कर्म नैमित्तिकम् इति उच्यते. एतत् सर्वं करणीयं भवति. तर्हि प्रायश्चित्तं किं? पापक्षयसाधनं चान्द्रायणादिकं. ये च यानि च कर्माणि पापक्षये साहाय्यं कुर्वन्ति. अहं यत्किञ्चित् पापं कृतवान्, तत् निवारयितुम् अहं यत्किञ्चित् कर्म करोमि, तादृशं सर्वं प्रायश्चित्तं कर्म इति उच्यते. उदाहरणार्थं चान्द्रायणं, पुनश्च कृच्छ्र, अतिकृच्छ्र, अर्धकृच्छ्र, एकभक्त, गोव्रत, पर्णकूर्च, अघमर्षण इत्येवं बहूनि सन्ति. इतोपि तत्र स्थानं नास्ति. अतः तर्हि चान्द्रायणम् इत्यस्य कः अर्थः? एकः साधकः भवति, तस्य कश्चन यत्किञ्चित् पापं कृतवान्, सः किं कुर्यात्? चन्द्रस्य गतिं दृष्ट्वा अद्य शुक्लपक्षस्य प्रथमा तिथिः, अद्य सः एकमेव खादेत्, एकवारं स्वीकृत्य खादति, समाप्तं. द्वितीयदिनं द्वयं स्वीकरोति, तृतीयदिनं त्रयम् इत्येवं चतुर्दश्यां तिथौ चतुर्दशं स्वीकरोति. तर्हि पञ्चदशी नास्ति इत्युक्तौ पौर्णिम्यां किं करोति? तर्हि उपवासः करणीयः. समग्रदिनम् उपवसनम् इत्युक्तौ देवस्य निकटे वसनम् इत्यर्थः. सर्वदा संकीर्तने भजने तु रतः भवेत् इत्यर्थः. अग्रे किं भवति? कृष्णपक्षस्य दिनं खलु. तर्हि तदग्रिमदिने 13 खादेत्, अनन्तरं 12, अनन्तरं 11 इत्येवं न्यूनं कृत्वा अन्तिमं चतुर्दश्या एकवारमेव स्वीकरोति. पुनः अमावास्यां पुनः उपवासः इत्येवं चान्द्रायणव्रतः विद्यते. प्रायश्चित्तसाधनं, प्रायश्चित्तं कर्म इति. अतः यदि पापं कृत्वा एतत् सर्वं कुर्मः इति चिन्तयामः चेदपि सुलभं नास्ति, कष्टमेव भवति. तर्हि उपासना इत्युक्तौ कः अर्थः? सगुणब्रह्मविषयकाः उपासनाः सर्वदा सगुणब्रह्मविषयकाः एव भवन्ति. मया तु तद्दिने उक्तमासीत् त्राटकादिकं तद्वत् शाण्डिल्यविद्याम् एतत् उपासनादिविषये बह्व्यः उपासनाः छान्दोग्योपनिषदि वर्णिताः सन्ति. मधुविद्या, शाण्डिल्यविद्या, अहङ्ग्रहोपासना, पुनः किं पुरुषविद्या, उपकोसलविद्या, संवर्गविद्या. संवर्गविद्यादिकं ब्रह्मसूत्रेषु बहुधा चर्चितम्. अनन्तरं किं पञ्चाग्निविद्या, भूमविद्या, दहरविद्या, दहरादिकरणं, भूमादिकरणम् इत्येवं ब्रह्मसूत्रे वर्तते. किमर्थम् एतदस्ति, कथम् उपासना करणीया, अनेन उपासनेन ब्रह्म लभ्यते वा न वा इत्यादि. ब्रह्म लभ्यते, उपासनेन निश्चयेन ब्रह्म लभ्यते. परन्तु सः यच्च ब्रह्म लभ्यते, यच्च ब्रह्म प्राप्नुमः, तत् ब्रह्म अन्तिमं वा इति प्रश्ने सति अन्तिमं न, सः सगुणब्रह्म एव. अतः उपासनया केवलं सगुणब्रह्मणः प्राप्तिः भवति, न तु साक्षात् आत्मनः सूपर् कान्शियस्नेस् इत्यादि तादृशरूपेण यः विद्यते तस्य प्राप्तिः सर्वात्मना न भवति. अतः एव किं तत् प्रथमम् ईशावास्योपनिषदि अपि ते कर्म कुर्वन्तु इति वदन्ति,
विद्या अविद्या इति सर्वमपि विस्तरेण विवरणं कृत्वा अग्रे किं वदन्ति हिरण्मयेन पात्रेण इति आगच्छति खलु अहं भवतः समीपे अस्मि इदानीं भवतः निकटे एव अस्मि कः सः भवान् परमेश्वरः हिरण्यगर्भः वैश्वानरः यत्किञ्चित् वदन्तु भवन्तः परन्तु अहं तत्रैव स्थास्यामि अग्रे गमनं न भवति मम यतोहि मम उपासनया अहम् अत्र आगतः न तु साक्षात् ब्रह्मज्ञानं प्राप्य अतः हिरण्यगर्भेण समं भवामि तस्य समम् इत्युक्तौ समानता स्यात् परन्तु साक्षात् आत्मनः ज्ञानं न भवति इत्यर्थः अग्रे विधियानपि तत्र उक्तं महामृदः सत्यम् ईशावास्योपनिषदि सत्यं किं कारणे महामृदः सर्वं ब्रह्ममेव सर्वम् ईशः अग्रे अस्तु यदि ब्रह्मज्ञानं कर्मणा न भवति तर्हि नित्यानां कर्मणां फलं किम् इति प्रश्नः यदि ब्रह्मज्ञानं कर्मणा न सिद्ध्यति यत्किञ्चित् कर्म करोमि तेन ब्रह्मज्ञानं न लभ्यते तर्हि कर्मणां फलं किम् इति प्रश्नः तर्हि ते वदन्ति पश्यन्तु बुद्धिशुद्धिः परं प्रयोजनम् तत्रैव बुद्धिशुद्धिः परं प्रयोजनम् उपासनानां चित्तस्य एकाग्रता नित्य नैमित्तिक कर्मणां फलं किम् इति आगतमासीत् खलु पूर्वं वयं दृष्टवन्तः नित्य नैमित्तिक कर्मणां फलम् अस्ति फलम् इत्युक्तौ चित्तस्य शुद्धिः बुद्धेः शुद्धिः एव परं प्रयोजनम् इत्यर्थः बुद्धेः शुद्ध्यर्थं केवलं चित्तस्य शुद्ध्यर्थं केवलम् अहं नित्य नैमित्तिक कर्माणि करोमि तदेव परमं प्रयोजनं तद्विना अन्यत् यत्किञ्चित् प्रयोजनं न भवति इत्युक्तौ अहम् अत्र उपविश्य नित्यं कर्म सन्ध्यावन्दनं करोमि चेत् अहं यत्किञ्चित् प्राप्नोमि इति न भवति अणिमादिसिद्धिं प्राप्नोमि इति न भवति परन्तु तेन कर्मणा मम चित्तस्य शुद्धिः भवति इत्यर्थः अतः एव खलु गायत्री मन्त्रादिकं सर्वे जपेयुः इति वदन्ति छात्राः इत्युक्तौ तेषां चित्तः शुद्धं भवेत् नैर्मल्यं भवेत् इति धिया तादृशं सर्वं प्रबोधते उपासनानां किं चित्तस्य एकाग्रता मधुविद्यायाम् उच्यते मधु सम्यक् विस्मरामि इदानीं मधु इत्युक्तौ किं तत् हनीकोम् इति उच्यते मधु सः मधुविद्यायां तस्य उदाहरणं स्वीकृत्य सूर्यस्य उपरि एकाग्रतां संस्थाप्य यत्किञ्चित् कर्म तत् उपासने उपासना सो तेन उपासनेन चित्तस्य एकाग्रता भवति तर्हि नित्यं कर्म तेन किं सिद्ध्यति धर्मः सिद्ध्यति धर्मेण किं भवति पापहान्या किं भवति चित्तस्य शुद्धिः किं भवति संसार याथात्म्य अवबोधः संसारस्य याथात्म्यता किम् अस्ति संसारः एव बन्धः इति ज्ञानं तदा भवति यदा चित्तशुद्धिः भवति तदा केवलं ज्ञायते संसारः अयं यः अस्ति सः नास्ति सः बन्धदायकः इति ज्ञायते इत्यर्थः याथार्थ्य अवगमनं तदा भवति तेन च किं भवति वैराग्यं यदा संसारस्य वस्तुस्थितिः अवगम्यते तदा किं सिद्ध्यति वैराग्यमेव सिद्ध्यति इत्यर्थः विरागः तो वैराग्यमपि मुमुक्षुत्वम् इत्यस्य कः अर्थः मोक्षे इच्छा अहम् एतत् सर्वं त्यक्तवान् इति चेत् कुत्र आशा भवति आशा तु कुत्रचित् न भवति यदि भवेत् तर्हि मुमुक्षुः अहं मुक्तः भवामि इति इच्छा भवति अतः मुमुक्षुत्वेन किं सिद्ध्यति मोक्षेच्छा भवति चेत् उपाय अन्वेषणं कथम् अहं मुक्तः भवामि इति उपायस्य चिन्तनम् अनन्तरं सर्वकर्मसन्न्यासः इत्युक्तौ कः कर्मणां विधिना परित्यागः इत्युक्तौ सन्न्यासस्वीकारः इत्यर्थः अहं सन्ध्यावन्दनं त्यक्तुं शक्नोमि नित्यकर्म नैमित्तिककर्म अपि त्यक्तुं शक्नोमि श्राद्धादिकं न करोमि तथा कर्तुं शक्नोमि परन्तु तदा यदि विधिवत् सन्यासं स्वीकृतवान् तर्हि केवलम् अहम् एतत् सर्वं कर्म त्यक्तुं मम अधिकारः अस्ति यदि अहं संसारे एव सन्यासी न भूत्वा अहं संसारे अग्रे गच्छामि पत्नी पुत्र इत्यादि रूपेण चेत् अहं कर्म सर्वात्मना मया कर्म कुर्यादेव करणीयमेव इत्यर्थः भवति अतः सन्यासिनां केवलं भवन्तः दृष्टं तस्य सन्यासिनां यज्ञोपवीतादिकं न भवति यद्यपि ते ब्राह्मणाः किमर्थं ते कर्म त्यक्तवन्तः इत्यर्थः केवलं सन्यासिनां कर्मे त्यागः सर्वकर्मसन्न्यासः अस्ति तर्हि अन्यत् योगाभ्यासः अनन्तरं तत्त्वमस्यादि वाक्यार्थप्रज्ञानं तत्त्वमसि इत्यादि वाक्यार्थस्य अवगमनं
अनन्तरम् अविद्योच्छेदः, येन च अविद्यायाः उच्छेदः भवति, मायायाः गमनं भवति। अतः अन्ते च स्वात्मनि एव अवस्थानम्। एतावत् सर्वं नित्यं कर्मतः आरभ्य अहम् अविद्योच्छेदः इति पर्यन्तं सर्वं कृत्वा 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 एकम् एकं स्तरम् उपरि गत्वा आगतवान्। अन्ते कुत्र गतवान्? स्वात्मनि अवस्थानम्। अन्ते च अहमेव अन्तिमः, अहमेव अन्तिमं सत्यं, तदेव चैतन्यम् इति अवगमनं तत्र भवति इत्यर्थः। अयं तु अस्ति सुरेश्वराचार्याणां प्रायेण कार्यकारणं स्यात् अयं विचारः। तत्र लिखितमस्ति सुरेश्वराचार्येण नैष्कर्म्यसिद्धिः इति ग्रन्थः। नैष्कर्म्यसिद्धिः इति ग्रन्थे एवं विवरणं दत्तमस्ति। नित्यनैमित्तिक उपासनानां प्रासङ्गिकं फलं पितृलोकदैवलोकप्राप्तिः। चित्तशुद्धिः भूत्वा इदानीं तत्र द्वयमस्ति। अपरः विचारः अस्ति, भवन्तः जानन्ति वा? एकः विचारः अस्ति, मरणसमये नवरन्ध्राः भवन्ति खलु सर्वेषु। मरणसमये जीवः कुतः बहिः गच्छति इति प्रश्नः। यदि ब्रह्मरन्ध्रतः गच्छति वा, यदि नेत्रात् मुखात् कथं गच्छति इति प्रश्नः। तत्र शास्त्रं वदति, यदि सः मुण्डे, मुण्डः इत्युक्तौ शिरः इत्यर्थः, मुण्डे विद्यमानरन्ध्रात् बहिः गच्छति जीवः अस्मिन् जन्मनि, तर्हि अग्रे सः पितृलोकादिकं प्राप्य पुनः उत्तमजन्म एव उत्तमजन्म इत्युक्तौ मनुष्यजन्म प्राप्नोति इत्यर्थः। शरीरे विद्यमानरन्ध्रद्वारा यदि बहिः गच्छति तर्हि प्राणिजन्म, पुनश्च पशुपक्षी कीट किन्तु सस्य खग मृग इत्येवं सः वदति, शास्त्रं वदति। सस्यं वा प्राणी वा पक्षी वा कीटः वा इत्येवं जन्म स्यात्। किमर्थं तेषां जन्म तथा भवति? कर्मद्वारा एव। यस्य कर्म अस्मिन् जन्मनि उत्तमम् अस्ति, सः तस्य जीवः उपरि विद्यमानात् रन्ध्रात् बहिः गच्छति, पुनश्च मनुष्यजन्म एव प्राप्नोति। यदि अधस्तात् विद्यमानात् गच्छति तर्हि तस्य जन्म किं भवति? मनुष्यजन्म अपि भवितुं न शक्नोति इत्यर्थः। भगवद्गीतायाम् उक्तमस्ति, श्लोकः न स्मर्यते। अतः यदि नित्यनैमित्तिक उपासनाद्वारा अहम् अस्मिन् जन्मनि यदि ब्रह्म प्राप्तुं न शक्नोमि, तर्हि अग्रिमजन्म भवत्येव। वासनाद्वारा अग्रे मम अनुष्ठानादिकं भवति अग्रिमजन्मनि। तत्र पुनः अहं पितृलोक अथवा देवलोकं सम्प्राप्य मनुष्यस्य जन्मनि एव पुनरागत्य अहं कर्म करोमि इत्यर्थः। अतः अन्तिमा पङ्क्तिः तदेव, कर्मणा पितृलोकः विद्यया देवलोकः इति श्रुतिः अस्ति। तमेतम् आत्मानं ब्राह्मणाः विविदिशन्ति यज्ञेन तपसा ब्रह्मचर्येण इत्यादिकं श्रुतिवाक्यानि यत्र यत्र आगतानि उदाहृतानि सन्ति तत्र। इदानीम् अंशत्रयं समाप्तं। किं तत् के ते अंशाः? प्रथमः विधिवदधीतवेदवेदाङ्गः। द्वितीयः अंशः आसीत् आपाततः अधिगत अखिलवेदार्थः अस्मिन् जन्मनि जन्मान्तरे। तृतीयः अंशः वर्तते काम्यनिषिद्धं वर्जयित्वा नित्यनैमित्तिक प्रायश्चित्त उपासना कर्म अनुष्ठानम्। अन्तिमः अंशः विद्यते निर्गत निखिल कल्मषतया नितान्त निर्मल स्वान्तः साधना चतुष्टय संपन्नः एव अधिकारी इत्यर्थः। ओके, पूर्वम् एकं स्लैड् आसीत् वा? नास्ति सम्यक् अस्ति। एवं पूर्वोक्तरीत्या करणेन कल्मषं गत्वा शुद्धान्तःकरणः भवति, चित्तशुद्धिः भवति नित्यनैमित्तिककर्मणा इति उक्तम्। अतः निर्गतं निःशेषेण गतं, तत्र अवशिष्टं किमपि नास्ति, शेषः नास्ति। रिमेनिंग नथिंग इज रिमेन्ड देयर। सो अतः निर्गतं। किं निर्गतं? निखिल कल्मषं, समग्रं कल्मषं, पापादिकं यद्यद् अस्ति मयि तत्सर्वं गतं नित्यनैमित्तिकादि कर्मानुष्ठानेन। पुनश्च कल्मषतया नितान्त निर्मलस्वान्त अहम् अभूवं, तदेव प्रशान्तचित्ताय। स्मरति वा? निर्मलस्वान्तः इत्युक्तौ समग्रम् अहमिदानीं प्रशान्तचित्तः अभूवम् इत्यर्थः। तादृशः भूत्वा ततः साधनाचतुष्टयः इत्युक्तौ अग्रे पुनः उच्यते किमिति। तर्हि तत्र साधनाचतुष्टयं किं तर्हि? साधना एतत् यदि करोति तर्हि सः साधना, तस्य साधना इतः आरभ्यते। एकस्य ब्रह्मज्ञानिनः साधना इदानीम् आरभ्यते। एवम् अधिकारी
अधिकारी इत्युक्तौ वेदवेदान्तम् अधीय अर्थानाम् अवगमनं नित्यादिकर्मणाम् अनुष्ठानं येन च तस्य चित्तशुद्धिः भवति। चित्तशुद्धिः अभूत् इत्यस्य अर्थः साधनायाम् अर्हः इत्यर्थः। यदि he is eligible to perform his sadhana, then his sadhana starts from where nitya vastu vivekah pratham nitya anitya nityam kim anityam kim iti vivekah iti chintanam आरभ्यते। ब्रह्म एव नित्यं वस्तु, ब्रह्म भिन्न अखिलं सर्वम् अनित्यम् इति चिन्तनं नित्यानित्य वस्तु विवेकः। चिन्तनमिति न इति विवेकः आगच्छेत्। विवेकः इत्यस्य कः अर्थः? एकं पुष्पं भवति तत्र बहिः बहु सुन्दरमस्ति, मम मनः वदति चेत् बहु सुन्दरमस्ति पुष्पम्, अहं तत् स्वीकरोमि वा न वा इति सङ्कल्पविकल्पात्मकं। तदा बुद्धिः वदति, किञ्चित् बुद्धिः विवेकरूपेण वदति अस्तु भवान् स्वीकृत्य गच्छतु इत्युक्तौ बुद्धेः शुद्धता नास्ति इत्यर्थः। यदि बुद्धिः वदति मास्तु सस्ये एव भवतु, यदि भवान् तत् स्वीकरोति अद्य सायङ्काले तद् गच्छति, यदि सस्ये एव भवति तर्हि दिनद्वयं वा दिनत्रयं वा तथैव अवशिष्यते, सर्वेपि दृष्ट्वा सन्तुष्टाः भवन्ति, अतः त्यजतु इति विवेकपुरस्सरं बुद्धिः वदति। अतः इदानीं तत्र किम् अस्ति? बुद्धेः शुद्धता अपि अस्ति इत्यर्थः। एवं विवेकः यस्य भवति सः साधनाद्वारा एवं नित्यानित्यवस्तुनोः मध्ये विवेकः साधयेत् इति प्रथमः अंशः। द्वितीयः अंशः कः? इहामुत्रार्थफलभोगविरागः। इह इत्युक्तौ कः अर्थः? इह अत्र भूमौ आमुत्र इत्यस्य कः अर्थः? उपरितनलोके, अथवा स्वर्गादिलोके इत्यर्थः। स्रक्चन्दनवनितादिविषयेभ्यः ऐहिकानां विरागः। ये च भूमौ वसन्ति जनाः वयम् अस्माकं विरागता वैराग्यं भवेत्। कुत्र? स्रक् चन्दन वनितादिविषयेभ्यः। सर्वं सुखादिकं यद्यत् प्राप्यते तत् सर्वं ते उक्तवन्तः। चन्दनादि चन्दनागरु इत्येव वदन्ति। सुमधुरवासना सुमधुर इत्युक्तौ इन्द्रिय रुचिकराः विषयाः। समीचीनं दृश्यम् अहं पश्यन्नेव भवामि तद् न भवेत्, सुन्दरं गानं शृण्वन्नेव भवामि तद् न भवेत् इत्येवम् इन्द्रियद्वारा सुखानि यानि आगच्छन्ति तत्र वैराग्यं सम्पादयेत्। अत्र अस्यां भूमौ प्रथमं। पुनश्च किमर्थं तथा कुर्यात्? अनित्यत्वात् तेषां वस्तूनाम् अनित्यता अस्ति। ते नित्याः न सन्ति, नित्यानि वस्तूनि न तानि सर्वात्मना अनित्यानि एव इत्यर्थः। पुनश्च अमृतादिभोगेभ्यः आमुष्मिकानां विरागः अनित्यत्वात्। आमुष्मिकानाम् इत्युक्तौ स्वर्गादिलोकेषु ये च विराजमानाः, इतः वयं देवाः इति कथयामः खलु, तेपि अत्र यत्किञ्चित् कर्म कृत्वा उपरि गत्वा इदानीं सुखे उपविशन्ति। तेषां कर्म कर्तुमपि अधिकारः नास्ति, तेषां तु तत्र सुखमेव तावदेव, किमपि न भवति। तत्र अमृतादिभोगेभ्यः तादृश अमृतादि इत्युक्तौ अमृता किमपि तत्सर्वं त्यजेत्, तत्र वैराग्यं सम्पादयेत् इत्यर्थः। किमर्थं? तेषामपि अनित्यत्वं एव। कठोपनिषदस्ति शृङ्का किं वदति सः नचिकेतः? यमः वदति खलु भवान् किं स्वर्णादिकं स्वीकरोतु, सुवर्णं स्वीकरोतु, किमपि अश्वं स्वीकरोतु इति चेत् मास्तु, भवान् स्वर्णशृङ्खलां मह्यं यच्छन् अस्ति, एतत् सर्वं मास्तु, मह्यं ब्रह्मज्ञानमेव अपेक्षितं तद्वत् अत्र। अतः अनित्यवस्तूनाम् उपरि वैराग्यं भवेत्, नित्ये ब्रह्मणि मनः भवेत् इत्यर्थः, बुद्धिः भवेत् इत्यर्थः। द्वितीयं साधनं। तृतीयं किम् अस्ति? शमादिषट्कसम्पत्तिः इत्यर्थः। शमादिषट्कं किम्? शमादिषट्कं शमादमशिक्षा सन्तोष तपस्वाध्याय भिन्नं खलु, तत्र अस्ति खलु शमादम उपरति तितिक्षा समाधान श्रद्धा, एते षट् शमादयः इति कथ्यन्ते। तद्विषये अग्रे अन्तिमम् अस्ति मोक्षः। प्रथमतया किं भवेत्? मोक्षे इच्छा भवेत्। यदि कस्याश्चन व्यक्तेः मोक्षे इच्छा एव नास्ति, कथं वा मोक्षः प्राप्यते तस्य? इदानीं प्रश्नः, यदि कश्चन मुक्तः भवेत्, ब्रह्मज्ञानं प्राप्नोति, तर्हि तस्य आशा न भवेत् खलु, तर्हि मोक्षं कामना न भवेत् खलु। मम कृते मोक्षः अपेक्षितः इति या आशा अस्ति सा किं करोति? कामः एव करोति। मोक्षस्य विषये कामः, तर्हि तेन किमपि कापि हानिः नास्ति वा इति प्रश्नः। सत्यं खलु?
इच्छा न भवेत् कुत्रापि इति प्रश्नः इति उक्तं पूर्वं मोक्षे इच्छा accepted so we should not have any desires on anything but I am having desire on moksha whether that is right or wrong is a question. That's the reason I put that this one there that animated thing. I am washing my hands. Okay, now it's a good time to explain. Last half an hour is water. Yeah. So, इदानीं प्रतिदिनम् अहं कोरोना अस्ति इदानीं तत् प्राक् किञ्चित् एवं प्रक्षालनं कृत्वा गच्छामि स्म। इदानीम् अहं किमपि एक्स्ट्रा एड् कृत्वा पृच्छामि तत् किं तर्हि किं सोप् सर्वं संस्थाप्य अहं वाश् करोमि तत् किं तर्हि तत् सोप् इति युक्तं वा सोप् उत्तमम् अस्ति वा उत्तमम् इत्युक्तौ खादितुं योग्यं वा अहं सोप् न खादामि खलु इत्युक्तौ हस्ते विद्यमान मालिन्यस्य निवारणार्थम् अपरं मालिन्यं स्वीकरोमि सत्यं खलु तत्र दोषः नास्ति तद्वदेव अन्तिमलक्ष्यार्थं मम एका एव इच्छा भवति या मोक्षेच्छा अतः तत्र दोषः नास्ति एवं सो तद्वत् इदानीं शमादम उपरति तितिक्षा समाधान श्रद्धा इति शमादिशब्दसम्पत्तिः एतद्विषये वयम् अग्रिमकक्षायां पश्यामः।